हिरण्यवर्णां हरिणीं सुवर्णरजत्सृजां चन्द्रामृण्यमयीं लक्ष्मीं जातवेदो आवह ताम आवह जातवेदो लक्ष्मीमन्पगामिनीं यस्यं हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपवै श्रीर्मा देवी जुष्टाम् कांसोस्मितां हिरण्यप्रकारामाद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवै श्रियम् चन्द्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे आदित्यवर्णे तप्सोऽधिजातो वनस्पतिस्त्वृक्षोत बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तराश्च बाह्या अलक्ष्मीः उपैतु मा देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिन् राष्ट्रे अस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपवै श्रियम् मनसः कामकूतीं वाचः सत्यमशीमहि पशूनां रूपमनस्य मयि श्रियः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वास्य मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिक्लितवस्मे गृहे निच देवी मातरं श्रियं वास्य मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह आर्द्रां यः करिणीं यष्ठिं स्वर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो आवह ताम आवह जातवेदो लक्ष्मीमन्पगामिनीं यस्यं हिरण्यं प्रभूतं गावो दास्यश्वान् विन्द्यं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जिहुदाज्यं अन्नवहम् सूक्तं पंचदर्शं च श्रीकामः सततं जपेत् हिरण्यवर्णां हरिणीं सुवर्णरजत्सृजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह ताम आवह जातवेदो लक्ष्मीमन्पगामिनीं यस्यं हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपवै श्रीर्मा देवी जुष्टाम् कांसोस्मितां हिरण्यप्रकारामाद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवै श्रियम् चन्द्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे आदित्यवर्णे तप्सोऽधिजातो वनस्पतिस्त्वृक्षोत बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तराश्च बाह्या अलक्ष्मीः उपैतु मा देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिन् राष्ट्रे अस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपवै श्रियम् मनसः कामकूतीं वाचः सत्यमशीमहि पशूनां रूपमनस्य मयि श्रियः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वास्य मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिक्लितवस्मे गृहे निच देवी मातरं श्रियं वास्य मे कुले
आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह। आद्रां यः करिणीं यष्ठिं स्वर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह। ताम आवह जातवेदो लक्ष्मीमन्पगामिनीं यस्यं हिरण्यं प्रभूतं गावो दास्यश्वान् विन्द्यं पुरुषानहम्। यः शुचिः प्रयतो भूत्वा जिहुदाज्यं अन्नवहम् सूक्तं पंचदर्शं च श्रीकामः सततं जपेत्। हिरण्यवर्णां हरिणीं सुवर्णरजत्सृजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह। ताम आवह जातवेदो लक्ष्मीमन्पगामिनीं यस्यं हिरण्यं विन्द्यं गामश्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपवै श्रीर्मा देवी जुष्टाम्। कांसोस्मितां हिरण्यप्रकारामाद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवै श्रियम्। चन्द्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टमुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्वृक्षोतबिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तराश्च बाह्या अलक्ष्मीः। उपैतु मा देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिन् राष्ट्रे अस्मिन् कीर्तिं वृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपवै श्रियम्। मनसः कामकूतीं वाचः सत्यमशीमहि पशूनां रूपमनस्य मयि श्रियः श्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वास्य मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिक्लितवस्मे गृहे निच देवी मातरं श्रियं वास्य मे कुले। आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह। आद्रां यः करिणीं यष्ठिं स्वर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह। ताम आवह जातवेदो लक्ष्मीमन्पगामिनीं यस्यं हिरण्यं प्रभूतं गावो दास्यश्वान् विन्द्यं पुरुषानहम्। यः शुचिः प्रयतो भूत्वा जिहुदाज्यं अन्नवहम् सूक्तं पंचदर्शं च श्रीकामः सततं जपेत्। हिरण्यवर्णां हरिणीं सुवर्णरजत्सृजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह। ताम आवह जातवेदो लक्ष्मीमन्पगामिनीं यस्यं हिरण्यं विन्द्यं गामश्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपवै श्रीर्मा देवी जुष्टाम्। कांसोस्मितां हिरण्यप्रकारामाद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवै श्रियम्। चन्द्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टमुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्वृक्षोतबिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तराश्च बाह्या अलक्ष्मीः। उपैतु मा देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिन् राष्ट्रे अस्मिन् कीर्तिं वृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीं
ईश्वरीं सर्वभूतानां तामिह वै श्रियम् मनसः कामकूतीं वाचः सत्यमशीमहि पशूनां रूपमनस्य मयि श्रियः श्रयतां यशः कर्दमेन प्रजाभूता मयि संभव कर्दम श्रियं वास्य मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिक्लितवस्मे गृहे निच देवी मातरं श्रियं वास्य मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह आद्रां यः करिणीं यष्ठिं स्वर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो आवह ताम आवह जातवेदो लक्ष्मीमन्पगामिनीं यस्यं हिरण्यं प्रभूतं गावो दास्यश्वान् विन्द्यं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जिहुदाज्यम् अन्नवहम् सूक्तं पंचदर्शं च श्रीकामः सततं जपेत् हिरण्यवर्णां हरिणीं सुवर्णरजत्सृजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह ताम आवह जातवेदो लक्ष्मीमन्पगामिनीं यस्यं हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपवै श्रीर्मा देवी जुष्टां कांसोस्मितां हिरण्यप्रकारामाद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मस्थितां पद्मवर्णां तामिह वै श्रियम् चन्द्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्त्वृक्षोत बिल्लवः तस्य फलानि तपसा नुदन्तु मायान्तराश्च बाह्या अलक्ष्मीः उपैतु मा देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिन् राष्ट्रे अस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिह वै श्रियम् मनसः कामकूतीं वाचः सत्यमशीमहि पशूनां रूपमनस्य मयि श्रियः श्रयतां यशः कर्दमेन प्रजाभूता मयि संभव कर्दम श्रियं वास्य मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिक्लितवस्मे गृहे निच देवी मातरं श्रियं वास्य मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह आद्रां यः करिणीं यष्ठिं स्वर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो आवह ताम आवह जातवेदो लक्ष्मीमन्पगामिनीं यस्यं हिरण्यं प्रभूतं गावो दास्यश्वान् विन्द्यं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जिहुदाज्यम् अन्नवहम् सूक्तं पंचदर्शं च श्रीकामः सततं जपेत् हिरण्यवर्णां हरिणीं सुवर्णरजत्सृजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह ताम आवह जातवेदो लक्ष्मीमन्पगामिनीं यस्यं हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपवै श्रीर्मा देवी जुष्टां कांसोस्मितां हिरण्यप्रकारामाद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मस्थितां पद्मवर्णां तामिह वै श्रियम् चन्द्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो
वनस्पतिस्त्वृक्षोतबिल्लवः तस्य फलानि तपसानुदन्तु मायान्तराश्च बाह्या अलक्ष्मीः उपैतु मा देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिन् राष्ट्रे अस्मिन् कीर्तिं वृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहो वै श्रियम्। मनसः कामकूतीं वाचः सत्यमशीमहि पशूनां रूपमनस्य मयि श्रियः श्रियतां यशः। कर्दमेन प्रजाभूता मयि संभव कर्दम श्रियं वास्य मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिक्लितवस्मे गृहे निच देवी मातरं श्रियं वास्य मे कुले। आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीम् चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। आर्द्रां यः करिणीं यष्ठिं स्वर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। ताम आवह जातवेदो लक्ष्मीमन्पगामिनीं यस्यं हिरण्यं प्रभूतं गावो दास्यश्वान् विन्द्यं पुरुषानः। यः शुचिः प्रयतो भूत्वा जिहुदाज्यं मन्नवहं सूक्तं पंचदर्शं च श्रीकामः सततं जपेत्। हिरण्यवर्णां हरिणीं सुवर्णरजत्सृजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। ताम आवह जातवेदो लक्ष्मीमन्पगामिनीं यस्यं हिरण्यं विन्देयं गामश्वं पुरुषानः। अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपवै श्रीर्मा देवी जुष्टाम्। कांसोस्मितां हिरण्यप्रकारामाद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मस्थितां पद्मवर्णां तामिहो वै श्रियम्। चन्द्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्त्वृक्षोतबिल्लवः तस्य फलानि तपसानुदन्तु मायान्तराश्च बाह्या अलक्ष्मीः उपैतु मा देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिन् राष्ट्रे अस्मिन् कीर्तिं वृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहो वै श्रियम्। मनसः कामकूतीं वाचः सत्यमशीमहि पशूनां रूपमनस्य मयि श्रियः श्रियतां यशः। कर्दमेन प्रजाभूता मयि संभव कर्दम श्रियं वास्य मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिक्लितवस्मे गृहे निच देवी मातरं श्रियं वास्य मे कुले। आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। आर्द्रां यः करिणीं यष्ठिं स्वर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। ताम आवह जातवेदो लक्ष्मीमन्पगामिनीं यस्यं हिरण्यं प्रभूतं गावो दास्यश्वान् विन्द्यं पुरुषानः। यः शुचिः प्रयतो भूत्वा जिहुदाज्यं मन्नवहं सूक्तं पंचदर्शं च श्रीकामः सततं जपेत्। हिरण्यवर्णां हरिणीं सुवर्णरजत्सृजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। ताम आवह जातवेदो लक्ष्मीमन्पगामिनीं यस्यं हिरण्यं विन्देयं गामश्वं पुरुषानः। अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं
श्रियं देवी मुपवै श्रीर्मा देवी जुष्टाम् कांसोस्मितां हिरण्यप्रकारामाद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवै श्रियम् चन्द्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टमुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे आदित्यवर्णे तप्सोऽधिजातो वनस्पतिस्वृक्षोत बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तराश्च बाह्या अलक्ष्मीः उपैतु मा देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिन् राष्ट्रे अस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपवै श्रियम् मनसः कामकूतीं वाचः सत्यमशीमहि पशूनां रूपमनस्य मयि श्रियः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वास्य मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिक्लितवस्मे गृहे निच देवी मातरं श्रियं वास्य मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह आर्द्रां यः करिणीं यष्ठिं स्वर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो आवह ताम आवह जातवेदो लक्ष्मीमन्पगामिनीं यस्यं हिरण्यं प्रभूतं गावो दास्यश्वान् विन्द्यं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जिहुदाज्यं मनवहं सूक्तं पंचदर्शं च श्रीकामः सततं जपेत् हिरण्यवर्णां हरिणीं सुवर्णरजत्सृजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह ताम आवह जातवेदो लक्ष्मीमन्पगामिनीं यस्यं हिरण्यं विन्द्यं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवी मुपवै श्रीर्मा देवी जुष्टाम् कांसोस्मितां हिरण्यप्रकारामाद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवै श्रियम् चन्द्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टमुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे आदित्यवर्णे तप्सोऽधिजातो वनस्पतिस्वृक्षोत बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तराश्च बाह्या अलक्ष्मीः उपैतु मा देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिन् राष्ट्रे अस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपवै श्रियम् मनसः कामकूतीं वाचः सत्यमशीमहि पशूनां रूपमनस्य मयि श्रियः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वास्य मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिक्लितवस्मे गृहे निच देवी मातरं श्रियं वास्य मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह आर्द्रां यः करिणीं यष्ठिं स्वर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो आवह ताम आवह जातवेदो लक्ष्मीमन्पगामिनीं यस्यं हिरण्यं प्रभूतं गावो दास्यश्वान् विन्द्यं पुरुषानहम् यः शुचिः प्रयतो
भूत्वा जिहुदाज्यं मन्नवहं सूक्तं पंचदर्शं च श्रीकामः सततं जपेत्। हिरण्यवर्णां हरिणीं सुवर्णरजत्सृजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। ताम आवह जातवेदो लक्ष्मीमन्पगामिनीं यस्यं हिरण्यं विन्देयं गामश्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपवै श्रीर्मा देवी जुष्टाम्। कांसोस्मितां हिरण्यप्रकारामाद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवै श्रियम्। चन्द्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टमुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्त्वृक्षोत बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तराश्च बाह्या अलक्ष्मीः। उपैतु मा देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिन् राष्ट्रे अस्मिन् कीर्तिं वृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपवै श्रियम्। मनसः कामकूतीं वाचः सत्यमशीमहि पशूनां रूपमनस्य मयि श्रियः श्रयतां यशः। कर्दमेन प्रजाभूता मयि संभव कर्दम श्रियं वास्य मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिक्लितवस्मे गृहे निच देवी मातरं श्रियं वास्य मे कुले। आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। आद्रां यः करिणीं यष्ठिं स्वर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। ताम आवह जातवेदो लक्ष्मीमन्पगामिनीं यस्यं हिरण्यं प्रभूतं गावो दास्यश्वान् विन्द्यं पुरुषानहम्। यः शुचिः प्रयतो भूत्वा जिहुदाज्यं मन्नवहं सूक्तं पंचदर्शं च श्रीकामः सततं जपेत्। हिरण्यवर्णां हरिणीं सुवर्णरजत्सृजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह। ताम आवह जातवेदो लक्ष्मीमन्पगामिनीं यस्यं हिरण्यं विन्देयं गामश्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपवै श्रीर्मा देवी जुष्टाम्। कांसोस्मितां हिरण्यप्रकारामाद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवै श्रियम्। चन्द्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टमुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्त्वृक्षोत बिल्लवः तस्य फलानि तपसानुदन्तु मायान्तराश्च बाह्या अलक्ष्मीः। उपैतु मा देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिन् राष्ट्रे अस्मिन् कीर्तिं वृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपवै श्रियम्। मनसः कामकूतीं वाचः सत्यमशीमहि पशूनां रूपमनस्य मयि श्रियः श्रयतां यशः। कर्दमेन प्रजाभूता मयि संभव कर्दम श्रियं वास्य मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिक्लितवस्मे गृहे निच देवी मातरं श्रियं वास्य मे कुले।
आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह। आद्रां यः करिणीं यष्ठिं स्वर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह। ताम आवह जातवेदो लक्ष्मीमन्पगामिनीं यस्यं हिरण्यं प्रभूतं गावो दास्यश्वान् विन्द्यं पुरुषानहम्। यः शुचिः प्रयतो भूत्वा जिहुदाज्यं मनवहं सूक्तं पंचदर्शं च श्रीकामः सततं जपेत्। महादेवै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः।